श्रीगुरुभ्यो नमः। इदानीं यत्रानेकविधमान्तर्यमिति परिभाषां पठामः। तत्र द्वितीयकक्ष्या। इतः पूर्वम् इदं वाक्यं पाठितं स्थान्यर्थाभिधानसमर्थस्यैव आदेशता इति सिद्धान्तात् यदर्थाभिधानसमर्थः यः सः तस्य आदेशः इति वैयाकरणरीत्या छात्राणां रीत्या उक्तम्। एवञ्च पाणिनिः किं करोति इत्युक्ते लोकप्रयोगे यः आदेशः यस्य अर्थस्य अभिधाने समर्थः, यः आदेशः इति मास्तु यः शब्दः लोके यस्य अर्थस्य अभिधाने समर्थः अस्ति तमेव शब्दम् आदेशत्वेन कल्पयति। कस्य आदेशत्वेन? स्थानिनः यः अर्थः विद्यते तादृशम् अर्थं बोधयितुं तदर्थसदृशलोकप्रसिद्धार्थं बोधयितुं यः शब्दः प्रसिद्धः तमेव कल्पयति इति तदुक्तम्। एवञ्च पद्मन्नोमास् इति कस्य उदाहरणम् इत्युक्ते अर्थतः सादृश्यम् इत्यस्य, गुणतः सादृश्यम् इत्यस्य वाग्हरिः इत्यादौ। वाग्हरिः वाक्हरिः इति विद्यते। तत्र हरिः इत्यत्र हकारस्य स्थाने पूर्वसवर्णं प्रवृत्तं। किम् आयातं? पूर्वत्र तावत् तत्र कवर्गः आगतः, काक ग घ ङ इति चत्वारः आगताः, क ख ग घ ङ इति। इदानीं लक्ष्ये तावत् हरिः इति हकारः विद्यते। हकारेण हकारस्य एतेषां पञ्चवर्णानां च मध्ये उत्पत्तिस्थानकृतम् आदृश्यम् अस्ति वा इत्युक्ते अस्ति, सर्वेषामपि अस्ति। अकुहविसर्जनीयानां कण्ठः इति हकारस्यापि कण्ठः उत्पत्तिस्थानम्, एतेषां पञ्चानामपि उत्पत्तिस्थानं कण्ठः एव। इदानीम् अस्माकं किं कार्यम् इत्युक्ते पञ्चानां मध्ये एकः एव चयनीयः, तदर्थम् उत्पत्तिस्थानं नोपकुरुते, अतः तत् त्यजामः। तदनन्तरम् अर्थः, हकारस्य यः अर्थः स एव एतेषां पञ्चानाम् एतेषाम् अर्थाः सन्ति वा इति पृष्टे तथा नास्ति, अर्थः एव नास्ति, तर्हि तदपि न अत्र उपकुरुते। गुणः इत्युक्ते प्रमाणम् इत्युक्ते मात्राकालः। मात्राकालः नाम उभयोः समानः एव। ह्रस्वहकारस्य तस्यापि एक अर्धमात्राकालः एतेषां पञ्चानामपि। तर्हि एतेषां पञ्चानां मध्ये यदि एकश्चयनीयः तर्हि तदर्थं गुणतः आन्तर्यं तत् एव आश्रयणीयं। गुणः नाम बाह्यप्रयत्नः इति उक्तं मया। लक्ष्ये यः हकारः विद्यते तस्य के बाह्ययत्नाः इति इदानीं पश्यामः वयं। हशः, संवाराः, नादाः, घोषाश्च इति उक्तं। तर्हि हकारस्य संवारः, नादः, घोषः इति एते त्रयः बाह्यप्रयत्नाः। संवारः, नादः, घोषः इति। तत्र द्वितीयचतुर्थौ शलश्च महाप्राणः इत्युक्तत्वात् हकारस्य महाप्राणः। एवञ्च हकारस्य संवारः, नादः, घोषः, महाप्राणः इति एते चत्वारः एव बाह्ययत्नाः। एतेषां पञ्चानां मध्ये एते चत्वारः अपि बाह्ययत्नाः कस्य सन्ति इति परीक्ष्यमाणे घकारस्य चतुर्थस्य एव एते सन्ति। घकारस्य किमुक्तं? हशः, संवाराः, नादाः, घोषः इत्युक्तं किल। हश् प्रत्याहारे अयमपि अन्तर्भवति। कः? घकारः। घकारः हश् प्रत्याहारवाच्यः एव। तर्हि तस्य संवारत्वं, तत्र संवारः, नादः, घोषः इति त्रयः यत्नाः। द्वितीयचतुर्थौ शलश्च महाप्राणः इत्युक्तं किल, अयं चतुर्थः। एवञ्च अयं महाप्राणः। एवञ्च संवारः, नादः, घोषः, महाप्राणः इति चत्वारः अपि कस्य सन्ति इत्युक्ते घकारस्य एव इति कृत्वा हकारस्य स्थाने घकारः। तेन किं भवति? वाग्घरिः इति रूपं सिद्ध्यति। इतरेषां चतुर्णां तावत् केषाञ्चित् एकः एव, केषाञ्चित् त्रयः इत्येवं रीत्या एव भवति। तत्र चतुर्विध बाह्यप्रयत्नं
बाह्यप्रयत्नानि तावत् बाह्यप्रयत्नानि कस्य सन्ति इति पृष्टे घकारस्य एव इति कारणात् स एव भवति एवं वाग्घरिः इति। एवञ्च तादृश उदाहरणानि किमर्थम् इत्युक्ते गुणतः आन्तर्यस्य उदाहरणानि। गुणतः वाग्घरिः इत्यादौ प्रमाणतः अदसोषेर्धातुदोमः इत्यादौ। तदनन्तरं प्रमाणतः आन्तरस्य उदाहरणम् अन्यत् अदसः असेः धातु उः दः मः। इदानीम् अदस् शब्दः इदानीम् अमु इति रूपं स्वीकुर्मः। अदस् इत्यतः परत्र औ इति प्रत्ययः सु औजस् अदस् सकारस्य त्यदादीनाम् अह इति अत्वम् अद पररूपम् अद अद औ इति भवति। वृद्धिः तेन अदौ इति भवति। इदानीम् अदसोऽसेर्धातुदोमः किम् अदसः इत्युक्ते अदस्य शब्दस्य अवयवीभूतात् दात् दकारात् परत्र विद्यमानस्य उः उकारः भवति। दः मः दः दकारस्य मकारः इत्युक्ते इदानीं किमस्ति अदौ इति अस्ति। अदौ इत्यत्र दकारः अस्ति वा? अस्ति। सः कस्य अवयवः? अदस् शब्दस्य अवयवः। अदसः दः भवतु। अदसः दः इति पञ्चमी विभक्तिः, अदसः इति षष्ठी, दः इति अत्र प्रथमं विद्यमानदः इति पञ्चम्यन्तम्। अदसः असेः दात् दात् इत्येव अस्ति भवतु। अदसः दात् इति विद्यते किल, दात् इति पञ्चम्यन्तम्। एवञ्च दकारात् परत्र विद्यमानस्य यस्य कस्यापि वर्णस्य उः उकारः भवति। प्रकृते कः विद्यते? औ इति विद्यते। औ इति उद्देश्यम्, उ इति विधेयम्। इदानीं पश्यन्तु, औ इति दीर्घः, उ इति तावत् ह्रस्वः। तत्र आ इति अष्टादशानां संज्ञा इति उक्तवत्, उ इत्यपि अष्टादश उकाराः। यद्यपि अयम् उकारः विधेयः अस्ति, विधेयकोटौ अस्ति, तथापि भाव्यमानोऽपि उकारः सवर्णान् गृह्णाति इति एका परिभाषा। तया परिभाषया उ इत्युक्ते अत्र अष्टादश उकाराणां ग्रहणं भवति। तर्हि आदौ इत्यत्र औ इति लक्ष्ये उद्देश्यत्वेन एक एव औकारः अस्ति। अष्टादश उकाराः विहिताः। एतेषाम् अष्टादश उकाराणां मध्ये औकारस्य स्थाने कः भवेत्? सदृशः भवेत्। सदृशः इत्युक्ते केन प्रकारेण सदृशः? किम् आधारीकृत्य सदृशः? उत्पत्तिस्थानम् आधारीकृत्य इत्युक्ते औ इत्यस्य ओदौतोः कण्ठोष्ठम् इति कण्ठोष्ठ्यत्वं तत्र तस्य। इदानीम् एतेषाम् अष्टादशानाम् अपि उकाराणां तावत् केवलं तावत् ओष्ठम् एव उत्पत्तिस्थानम् एतेषां। तर्हि अष्टादशानां मध्ये अत्यन्तं सदृशतमः इति कोऽपि नास्ति। एवञ्च स्थानतः आन्तर्यम् इति अत्र न आगच्छति। अर्थतः सादृश्यम् इति चेत् अर्थः एव नास्ति। गुणः इत्युक्ते बाह्यप्रयत्नाः तावत् उभयोः समानमेव। इत्युक्ते औ इति सोऽपि अच्, उ इति एते अष्टादश अकाराः अपि अज्वर्णाः एव। अज्वर्णानां बाह्ययत्नाः तावत् बाह्ययत्नाः एकादश सन्ति। एकादश बाह्ययत्नानां मध्ये 8 बाह्ययत्नाः व्यञ्जनवर्णानां कृते, 3 बाह्ययत्नाः स्वरवर्णानां कृते। तत्र विवाराः श्वासाः अस्ति किल, घोषाः अघोषाः इति आगच्छति किल। बाह्यप्रयत्नस्तु एकादशधा: विवार, संवार, श्वास, नाद, घोष, अघोष, अल्पप्राण, महाप्राण, उदात्त, अनुदात्त, स्वरितभेदात् इति आगच्छति। तर्हि एकादश। एतेषाम् एकादशानां मध्ये 8 तावत् 8 बाह्ययत्नाः व्यञ्जनवर्णानां, 3 उदात्त अनुदात्त स्वरिताः स्वरवर्णानां। तर्हि तत्र उभयोः अपि स्वरप्रयुक्तं किमपि नास्ति, सादृश्यं नास्ति। तर्हि गुणतः अपि आन्तर्यं नास्ति। तर्हि प्रमाणतः आन्तर्यम् इति एकम् अवशिष्टं। सत्यं प्रमाणम् इत्युक्ते मात्राकालः।
औ इति लक्ष्ये विद्यमानस्य उद्देश्यस्य तावत् दीर्घत्वात् द्विमात्राकाल तत्र मात्राद्वयम् अस्ति। इदानीम् एतेषाम् अष्टादशानां मध्ये दीर्घ ऊकारः विद्यते किल, तस्यापि द्विमात्राकालः इति कारणात् औकारस्य स्थाने ऊकारः एव आदेशः। तेन अदौ इत्यत्र औकारे स्थाने ऊकारे प्रवृत्ति अदू इति भवति। तदनन्तरं दः मः इति अत्र दः इत्यस्य षष्ठी विभक्त्यन्तत्वं, दकारस्य स्थाने मकारः, तर्हि अम् उ अमू इति रूपं भवति। एवञ्च प्रमाणतः अन्तरस्य किम् उदाहरणम् इति पृष्टे अदसोसेर्धातुदोमः। एवं रीत्या व्याकरणशास्त्रे तत्र तत्र यथा सम्भवं तत्तत् सादृश्यानि आन्तर्याणि तावत् स्वीक्रियन्ते इति। यत्र तावत् अनेकविधम् आन्तर्यं तत्र स्थानतः आन्तरस्य एव बलीयस्त्वं बोधितं। स्थानेन्तरतमः इति सूत्रे भाष्ये स्पष्टा एषा परिभाषा स्पष्टा विद्यते इति एनां परिभाषां समापयति। तदनन्तरं तावत् 15 इदानीं 14 परिभाषा विद्यते अर्थवद्ग्रहणे न अनर्थकस्य इति। ननु प्रोढवान् इत्यत्र प्रादुहोडोढ्येषयिष्येषु इति वृद्धिः स्यात् अतः। इदानीं पश्यन्तु, तत्र सूत्रेषु शब्दाः निर्दिश्यन्ते। पाणिनिः तत्तत् सूत्रेषु शब्दान् निर्दिशति। लोकप्रयोगापेक्षया व्याकरणप्रयोगे अयं भेदः, इदं वैलक्षण्यं विद्यते। लोकप्रयोगे यदा शब्दः प्रयुज्यते तदानीम् अस्माभिः अर्थः बुध्यते। घटम् आनय इत्युक्ते घटः इति घटम् इति शब्दं शृणुमः, परन्तु कम्बुग्रीवादिमन्तम् अर्थं तावत् वयं जानीमः। एवञ्च शब्दः श्रूयते, अर्थः बुध्यते। शब्दस्य स्वरूपम् अन्यत्, अर्थस्य स्वरूपम् अन्यत्। एवं रीत्या लोकव्यवहारः अस्ति। व्याकरणशास्त्रे कथम् इति पृष्टे, व्याकरणशास्त्रे शब्दम् आधारीकृत्य एव शब्दस्य एव प्रक्रियाः कार्याणि क्रियन्ते। अतः व्याकरणशास्त्रे यदि पाणिनिः शब्दम् उच्चारयति तर्हि तस्य वाच्यत्वेन लोकप्रसिद्धः अर्थः न ग्राह्यः, अपितु यः शब्दः उच्चरितः स एव शब्दः वाच्यत्वेन ग्राह्यः। अग्नेर्ढक् इत्यत्र अग्नेः अग्नि इति पाणिनिः वदति, तर्हि अग्निशब्दस्य अग्नि इत्येव वाच्यः। अकार गकार नकार इकार रूप अनुपूर्वी विशिष्ट शब्दः एव शब्दः एव वाचकः, स एव शब्दः वाच्यः। एवञ्च शब्द उच्चारणेन शब्दः एव ग्राह्यः इति सिद्धम्। स च शब्दः द्विविधः इत्युक्ते वाच्यत्वेन यः शब्दः विद्यते सः द्विविधः अस्ति। अनर्थकः शब्दः, सार्थकः शब्दः इति। तद् वयम् इतः परं पश्यामः। तत्र पाणिनिः एकं शब्दं सूत्रे वदति, उच्चारयति। तस्य शब्दस्य अर्थत्वेन द्वौ शब्दौ आगतौ। शब्दस्य वाच्यत्वेन द्वौ शब्दौ आगतौ। एकः शब्दः तावत् अर्थविशिष्टः अस्ति, अन्यः शब्दः अर्थरहितः अस्ति। एतयोः द्वयोः मध्ये अर्थसहितः शब्दः ग्राह्यः अथवा अर्थरहितः शब्दः ग्राह्यः। अर्थसहितशब्दम् आधारीकृत्य कार्यं कर्तव्यं, प्रक्रिया कर्तव्या, अथवा अर्थरहितशब्दम् आधारीकृत्य प्रक्रिया कर्तव्या इति प्रश्नः। कुत्र इति एकम् उदाहरणं। तत्र यदा एकस्य समुदायस्य कश्चन अर्थः विद्यते इति वयम् अङ्गीकुर्मः, शास्त्रप्रमाणेन वा भवतु लोकप्रमाणेन वा भवतु, यदा सम्पूर्णस्य वर्णसमुदायस्य कस्यचित् कश्चन अर्थः विद्यते इति वयं स्वीकुर्मः, तदानीं तस्मिन् समुदाये एकदेशस्य अर्थः नास्ति इति अस्माकं सिद्धान्तः। इदानीं पश्यन्तु,
ऋषभः इति एकं पदम् अस्ति। तस्य तावत् पुमान् गौः इति नाम इति अर्थः। वृषभः इत्यपि एकः शब्दः, तस्यापि पुमान् गौः इत्येव अर्थः। तर्हि ऋषभः इति अन्यः, वृषभः इति अन्यः, उभयोः अर्थः समानः। तत्र कश्चन छात्रः पृच्छति, सर् वृषभः इत्यत्र वकारं त्यक्त्वा ऋषभ इति अंशस्य अर्थः अस्ति वा? स एव किल अर्थः, ऋषभः इत्यत्र यः दृष्टः स एव किल अर्थः इति पृच्छति। तदानीम् अध्यापकः वदति, न तथा न। ऋषभः इति स्वतन्त्रशब्दे शब्दस्य अर्थः विद्यते। वृषभः इत्यत्र एकदेशस्य वकारं त्यक्त्वा एकदेशस्य ऋषभ इत्यस्य अर्थः नास्ति इति उत्तरं। किं कारणं? तथा यदि ऋषभ इत्यस्य वृषभ इत्यत्र विद्यमानस्य ऋषभ इति अंशस्य अर्थः विद्यते इति यदि वयम् अङ्गीकुर्मः तर्हि वकारः व्यर्थः स्यात्। अतः बहुत्र भाष्यादिषु कूप यूप सूप इत्यादिषु एते विचाराः कृताः। अतः समस्तवर्णविशिष्ट आनुपूर्वी विशिष्ट समुदायस्य एव अर्थः, एकदेशस्य अर्थः नास्ति। तर्हि एकदेशः अनर्थकः, समुदायः अर्थवान् विद्यते, एकदेशः तस्य समुदायस्य एकदेशः अनर्थकः स्यात् इति सिद्धान्तः भवतु। अन्यत् उदाहरणं पश्यन्तु। प्रादुहोढोढ्येषेष्येषु इति वार्तिकं। प्रात् ऊढ ऊह ऊढि इति आगच्छति। प्र इत्यस्मात् परत्र ऊढ इति शब्दः यदा अस्ति तदानीं वृद्धिः भवति। तेन प्र ऊढ इत्यवस्थायां वृद्धौ कृतायां प्रौढः इति रूपं सिद्ध्यति। इदम् इष्टं रूपं भवतु। ऊढवान् इति अन्यः शब्दः। ऊढः इति शब्दः तावत् इक्तप्रत्ययान्तः, वह् धातोः उपरि इक्तप्रत्ययान्तः। ऊढवान् इति तावत् तस्मादेव वह् धातोः परत्र क्तवतु प्रत्ययान्तः। क्त इति एकः प्रत्ययः, क्तवतु इति एकः प्रत्ययः। यदि आलोचयामः क्तवतु इत्यत्रापि क्त इति एकदेशः अस्ति ऋषभ वृषभवत्, तर्हि अस्माकं कः संशयः स्यात्? तवतु इत्यत्र एकदेशस्य क्त इत्यस्य अर्थः अस्ति वा, अस्ति किल इति संशयः स्यात्। परन्तु कः सिद्धान्तः? नास्ति। क्तवतु इत्यत्र एकदेशस्य क्त इत्यस्य अर्थः नास्ति इत्येव सिद्धान्तः। तर्हि ऊढ इति क्तप्रत्ययान्तम्, ऊढवत् ऊढवान् इति क्तवतु प्रत्ययान्तम्, ऊढ इत्यस्य अर्थः ऊढवान् इत्यत्र ऊढ इत्यस्य अर्थः नास्ति, सम्पूर्णस्य ऊढवान् इत्यस्य अर्थः अस्ति। एवमस्ति स्थितिः। इदानीं सूत्रं पश्यन्तु, वार्तिकं पश्यन्तु। वार्तिकं किमस्ति? प्रात् ऊढ। प्र इत्यस्मात् यदा ऊढशब्दः परत्र विद्यते इदानीम् ऊढ इति निर्दिशति आचार्यः। तर्हि ऊढ इति शब्दस्य वाच्यत्वेन कौ ग्राह्यौ? ऊढ इति शब्दस्य वाच्यत्वेन द्वौ शब्दौ प्राप्तौ। ऊढवान् इत्यत्र विद्यमान ऊढशब्दोऽपि प्राप्तः, ऊढः इति तवतु प्रत्ययान्त ऊढशब्दोऽपि प्राप्तः, द्वावपि प्राप्तौ। द्वयोर्मध्ये ऊढवान् इत्यत्र एकदेशः ऊढशब्दः अत्र प्राप्तः किल, सः अनर्थकः अस्ति, तस्य अर्थः नास्ति। तवतु प्रत्ययान्त ऊढ इति प्राप्तः किल, तस्य अर्थः अस्ति। एवञ्च उभयोर्मध्ये एकः सार्थकः, अन्यः निरर्थकः। सार्थकनिरर्थकयोः मध्ये सार्थकः एव ग्राह्यः। अर्थवत् ग्रहणे, अर्थवतः शब्दस्य ग्रहणे सति सम्भवे अनर्थकस्य न, अनर्थकस्य ग्रहणं न कर्तव्यं। तर्हि प्रात् ऊढ इत्यत्र ऊढशब्दे परे इत्यस्य सार्थक ऊढशब्दे परे, सार्थक ऊढशब्दे परे इत्युक्ते तप्रत्ययान्त ऊढशब्दे परे एव वृद्धिः, तेन प्रौढः इति रूपं सिद्ध्यति। प्र ऊढवान् इत्यत्र ऊढ इत्यस्य अंशस्य अनर्थकत्वात् तस्य ग्रहण अभावात्, कुत्र ग्रहणं? प्रादुहोढ इत्यत्र ऊढशब्देन अस्य ग्रहण अभावात् तत्र वृद्धिः न भवति।
यद्यपि आपाततः तत्रापि ऊढ अत्रापि ऊढ इति आपाततः प्रतीयते तथापि सः अन्यः अयम् अन्यः अस्य ग्रहणमेव नास्ति एवञ्च अत्र वृद्धिरेव न भवति एवञ्च अत्र आद्गुणः इति गुण एव भवति एवञ्च प्रौढवान् इत्येव रूपं भवति ननु प्रौढवान् इति इत्यत्र इत्युक्ते इति इष्टरूपे प्रादुहोढ इति वृद्धिः स्यात् वृद्धिः प्राप्नुयात् यदि वृद्धिः प्राप्नुयात् क्रियते तर्हि असाधुरूपं स्यात् अतः तस्य निवृत्तये कः उपायः इति पृष्टे अत आह तन्निवृत्तये वदति अर्थवद्ग्रहणे न अनर्थकस्य भवतु विशिष्टरूप उपादाने उपस्थितार्थस्य शब्दं प्रति विशेषणतया अन्वयसम्भवे त्यागे मानाभावः अस्याः मूलम् इदानीं चिन्तयन्तु एतादृशपरिभाषाः सन्ति किल एताः परिभाषाः पाणिनिव्याकरणे बहुत्र उपयुक्ताः उपलभ्यन्ते भाष्यादिषु उपलभ्यन्ते वार्तिकादिषु तद्वत् काशिकाग्रन्थादिषु व्याख्यानग्रन्थादिषु सर्वत्र एताः परिभाषाः उपलभ्यन्ते परन्तु एतासां परिभाषाणाम् एकामेकां परिभाषाम् आधारीकृत्य सम्पूर्णतया अस्याः परिभाषायाः अयमर्थः अयमेव अर्थः एतद्भिन्नः अर्थः नास्ति इयं परिभाषा तावत् अत्र ज्ञापिता इयं परिभाषा न्यायसिद्धा इयं परिभाषा सूत्रतः एव सिद्धा अस्ति इयं परिभाषा वचनरूपेण पठिता अस्ति अस्याः परिभाषायाः इतरैः या व्याख्या कृता सा व्याख्या असाधुः अथवा सा व्याख्या साध्वी इत्येवं रीत्या सम्पूर्णपरिभाषाणाम् आलोडनं कैः कृतम् इत्युक्ते नागेशभट्टैः तदेव परिभाषेन्दुशेखरग्रन्थस्य वैशिष्ट्यम् अन्यथा कथम् इतः पूर्वं स्थितिः कथम् आसीत् इत्युक्ते ते महान्तः व्याख्यातारः स्वस्वबुद्ध्यनुरोधेन तस्याः परिभाषायाः यथा यथम् अर्थवर्णनं कृत्वा तत्र तत्र कथञ्चित् रूपं स्वाधनं प्रदर्श्य गतवन्तः परन्तु नागेशभट्टाः एव बहु परिश्रमं कृत्वा भाष्यपरिश्रममपि भाष्यस्य महाभाष्यस्य आलोचनमपि बहुवारं कृत्वा तदनन्तरम् एतादृशरीत्या किञ्च परिभाषाः त्रेधा विभज्य तत्र प्रथमकाण्डे तावत् एताः परिभाषाः शास्त्रत्वसम्पादकप्रकरणम् इत्युक्ते याभिः परिभाषाभिः शास्त्रे शास्त्रत्वं सिद्ध्यति इत्युक्ते शास्त्रेषु शास्त्रत्वं सम्पादयन्ति याः परिभाषाः ताः शास्त्रत्वसम्पादकप्रकरणे निवेशितवान् तदनन्तरं तावत् तत्र बाधबीजप्रकरणम् इति उभयोः परिभाषयोः मध्ये उभयोः विध्योः मध्ये एकः विधिः बाधकः अन्यः बाध्यः किं कारणम् इति बाध्यबाधकभावसम्बद्धपरिभाषाः द्वितीयप्रकरणे निवेशितवान् तत्र बाधस्य बीजमपि प्रकटीकृतवान् बाधबीजप्रकरणम् इति अवशिष्टाः परिभाषाः तृतीये निवेशितवान् प्रकीर्णकाण्डम् इति तत्रापि यथा वा पूर्वपरिभाषायाः उत्तरपरिभाषया साकं सङ्गतिः स्यात् तादृशसङ्गति अनुरोधेन परिभाषाः क्रमेण व्याख्यातवान् इति वैशिष्ट्यम् इदानीं इयं परिभाषा केन प्रकारेण सिद्ध्यति इति पृष्टे सः वदति तत्र सूत्रार्थपर्यालोचनेन एव इयं परिभाषा सिद्ध्यति कथम् इत्युक्ते सूत्रे पाणिनिः एकं शब्दं निर्दिशति तं च शब्दं विशिष्टरूपेण सः वदति विशिष्टरूपेण उपादत्ते कथम् इत्युक्ते वार्तिकं स्वीकुर्मः प्रातु ऊढ इति विशिष्टशब्दं विशिष्ट इत्युक्ते आनुपूर्विविशिष्टं शब्दं सः निर्दिशति तर्हि आनुपूर्वी विशिष्टशब्दं यदा निर्दिशति तर्हि तस्य शब्दस्य वाच्यत्वेन कः प्राप्नोति तादृश आनुपूर्विविशिष्टशब्दः एव प्राप्नोति इत्युक्ते ऊढ इति वाचकस्य ऊढ इत्येव वाच्यः अर्थः एवञ्च ऊढ इति वाच्यार्थः वाच्यत्वेन शब्दः यदा आगच्छति
तस्यापि विशेषणत्वेन शब्दस्य विशेषणत्वेन वाच्यशब्दस्य विशेषणत्वेन तस्य अर्थाः आगच्छन्ति। इदानीं पश्यन्तु प्रात् प्रादुहोड प्रातु ऊह ऊढ इति निर्दिशति। ऊढ इत्यनेन ऊढ इति शब्दः प्राप्तः, शब्दद्वयं प्राप्तम्। एकस्य शब्दस्य विशेषणत्वेन अर्थः न आगतः। इत्युक्ते ऊढवान् इत्यत्र ऊढशब्दः विद्यते किल, सः अनर्थकः। यस्य समीपे अर्थः विद्यते स एव अर्थेन सह आगच्छेत्। यस्य समीपे अर्थः एव नास्ति सः कथं वा अर्थेन सह आगच्छेत्। तर्हि ऊढवान् इत्यत्र ऊढशब्दस्य अर्थः नास्ति इति कृत्वा सः स्वतः रिक्तः आगच्छति। तव तु प्रत्ययान्त ऊढशब्दस्य अर्थः अस्ति इति कारणात् अर्थेन सह आगच्छति। एवञ्च तव तु प्रत्ययान्त ऊढशब्दः सार्थकः विद्यते, अयं निरर्थकः विद्यते। इदानीं पश्यतु, इदानीम् अर्थः उपस्थितः, उपस्थितम् अर्थं त्यक्त्वा वार्तिके विद्यमान ऊढशब्देन केवलं निरर्थकम् एव यदि ऊढ इति शब्दं वयं स्वीकुर्मः तर्हि उपस्थितस्य अर्थस्य त्यागः कर्तव्यः। यदि उपस्थितस्य स्वयमेव उपस्थितः सः अर्थः, स्वयमेव उपस्थितस्य अर्थस्य यदि त्यागः कर्तव्यः तर्हि किमपि प्रमाणं स्यात्। किमर्थं त्यजसि, सः स्वतः एव आगतः किल, किमर्थं त्यजसि, तस्य उपरि कोपः विद्यते वा, कः कोपः, किमर्थं कोपः इति प्रश्नः आगच्छेयुः। तद्वत् अर्थः शब्दविशेषणत्वेन इत्युक्ते विशिष्टरूप उपादानं कुत्र कृतं, प्रमाणग्रन्थे। तस्य अर्थः कः, वाच्यभूतः शब्दः तत्सदृशः, तस्यापि विशेषणत्वेन कः आगतः, अर्थः आगतः। तस्य अर्थस्य त्यागे प्रमाणं नास्ति इति कृत्वा तेन अर्थेन सह एव शब्दः गृह्यताम्। इत्युक्ते सार्थकः एव शब्दः गृह्यताम्। अयं तावत् निरर्थकः इति कृत्वा स्वतः त्यज्यताम्। एवञ्च उपस्थितार्थस्य विशिष्टरूप उपादाने सति शब्दं प्रति उपस्थितार्थस्य विशेषणतया अन्वयसम्भवे सति त्यागे प्रमाणाभावः अस्याः मूलम् इति एवं। तदनन्तरं सः वदति, ननु शब्दस्य विशेषणत्वेन अर्थः प्राप्नोति इति उक्तवान् किल, अर्थोपि द्विविधः विद्यते। लोकप्रसिद्धः अर्थः, लोके अप्रसिद्धोपि शास्त्रे एव प्रसिद्धः इति अर्थः। एवञ्च उभयोः द्वयोः अर्थयोः मध्ये अर्थवान् इति उक्तवान्। इत्युक्ते अर्थेन सहितः अर्थवान्, अर्थः अस्य अस्ति इति अर्थवान्। तत्र अर्थः नाम लोकप्रसिद्धः लौकिकः अर्थः ग्राह्यः उत शास्त्रप्रसिद्धः इति पृच्छति। तदानीं वदति शास्त्रमात्रप्रसिद्धः अर्थः अपि गृहीतुं शक्यते। इत्युक्ते यदि कुत्रापि सूत्रे यदि क्त इति निर्दिशति तर्हि क्त इति तवतु प्रत्ययस्य एकदेशः क्त इत्ययं न ग्राह्यः। किं कारणम् इत्युक्ते अत्र पश्यतु, क्त इत्यस्य लोकरीत्या अर्थः एव नास्ति, परन्तु क्त इत्यस्य शास्त्ररीत्या एव अर्थः अस्ति। एवञ्च शास्त्रीयः यः अर्थः, शास्त्ररीत्या यः अर्थः, तादृश अर्थविशिष्टः शब्दः अपि ग्राह्यः, तद्रीत्या अर्थरहितः त्याज्यः इति। अत्र अर्थः कल्पित अन्वयव्यतिरेककल्पितः शास्त्रीयोपि गृह्यते इति संख्यायाः इति सूत्रे भाष्ये स्पष्टम्। एवञ्च शास्त्रप्रसिद्धानाम् अर्थानां तावत् न ग्रहणं, लोकप्रसिद्धान् अर्थान् आधारीकृत्य एव शब्दस्य सार्थकत्वम् अथवा निरर्थकत्वं निर्णेयम् इति तावत् न साधु, शास्त्रीयरीत्या अपि अर्थः ग्राह्यः इति वदति। एतावता समापयामः। श्रीगुरुभ्यो नमः।